नमः मङ्गलमूर्तये नमः काशीविश्वनाथाय नमः। अपवित्र पवित्रो वा सर्वावस्थं करोति वा यस्मरेत् पुण्डरीकाक्ष सवायाभ्यन्तरस्थिति कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। महामृत्युञ्जयाय नमस्कार नमो नमः। ब्रह्मसिंहाय नमः। लिम्बगलामि सर्वदुष्टानं वाचं पदं पदं स्तम्भय जीवाङ्कलबुद्धिविनाशाय लिङ्गं स्वाहा। नमस्कार नमो नमः। श्री गणेशाय नमः। श्री मङ्गलमूर्तये नमः। ओम। ये सामूहिक रुद्राभिषेक नमक चमक, सामूहिक रुद्राभिषेक नमक चमक, सामूहिक रुद्राभिषेक नमक चमक हो रहा है और ओडिशा के बरगढ़ में खजूर टिकरा चंद्रशेखर महारुद्र मंदिर में हो रहा है। सभी जयमान का कल्याण हो, मंगलमय हो। और भुवनेश्वर के सुनील मित्तल के माध्यम से, हो रहा है। जयमान का कल्याण हो। ओम मल्यादिनि सुगन्धीनि मालत्यादिनि भक्तिदो मयानि तानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्। भगवती सम्बसदा शिवाय महामृत्युंजयाय नमस्कार नमो नमः। ये 12 त्रिशूल चढ़ाया जा रहा है शंकर जी के ऊपर और सिल्वर गोल्ड का नागनागिन है, रुद्राक्ष माला है। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ प्रथमं च महादेवं द्वितीयं च महेश्वर तृतीयं शङ्करं नामं चतुर्थं वृषवाहनं पञ्चमं कृत्तिकासं च षष्ठं कामं गणासनं सप्तमं देवदेवेशं नीलकण्ठमथाष्टकं नवमं विस्कर्मणां दशमं पार्वतीपीठं रुद्रमेकादशं नादं द्वादशं शिवमुच्यते। नमः श्री विष्णु हरे विष्णु हरे विष्णोः। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कुरुक्षेत्रगया गंगा प्रभासि पुष्कराणि च एतानि पुण्यतीर्थानि सङ्कल्पकाले स्मरन्तिह। ॐ नमः श्री विष्णु हरे विष्णु हरे विष्णोः। ॐ शुक्लाम्बरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये स्फुरति सकलकल्याणं भाजनं यत्प्रयायते। पुरुषं तमजं नित्यं व्रजामि शरणं हरिशङ्खचक्रगदापाणि द्वारकानिलच्युत गोविन्दं पुण्डरीकाक्ष रक्ष मां शरणागत। नमः श्री विष्णु हरे विष्णु हरे विष्णोः। अद्य ब्रह्मतिथि पराधे श्वेतवाराह कल्पे वैवस्वतमन्वन्तराष्टावितमे कलियुगे कलिप्रथमचरणे यम्बुद्वीपे भारतवर्षे उत्कलप्रदेशे पुरी जगन्नाथ क्षेत्रे बरगढ़मण्डलान्तर्गत चंद्रशेखर महारुद्र विशिष्य परेः पिङ्गलनामधेय संवत्सरे सूर्योत्तरायणे मासानं मासप्तमे मासे वैशाखमासे कृष्णे पक्षे कृष्णाभ्यः प्रतिपदायं महापुण्यं तिथौ वासरादि अद्यः पूर्ववस्व पण्डितवासरे बुधवासरे स्वाति नामधेय नक्षत्रे सरस्वती श्री भास्करे तुलारासुतिथि श्री चंद्रमसे एवं जदास्थानवस्थिति भौमादिग्रह योग लग्न कर्ण मुहूर्तकांतकेश महगम पूर्वोक्तगुण विधि विशेषण विशिष्टायं पुण्यं पुण्यं तिथौ। ये सामूहिक रुद्राभिषेक नमक चमक हो रहा है और भुवनेश्वर के सुनील मित्तल के माध्यम से हो रहा है। सभी यजमान का कल्याण हो, मंगलमय हो। पूर्व संकल्पयजमानद्वारमभीष्टकामना सिद्धिपूर्वक ओम सुख समृद्धि वैभव अष्टलक्ष्मी प्राप्ति पूर्वक कोटि जनमार्जित पापक्षपूर्वक दीर्घायु प्राप्ति निमित्त वाणिज्य व्यापार क्षेत्रेषु उत्तरोत्तरोन्नति प्राप्ति पूर्वक जन्म जातकेषु बृहदशान्तरदशा प्रत्यन्तदशादिषु गोचरे इष्टस्थितानां सर्वदोष विवहन पूर्वक सर्वारिष्ट शांति पूर्वक मनोभीष्टकामना सिद्धि पूर्वक आयु आरोग्य ऐश्वर्य प्राप्ति पूर्वक ओम धर्म अर्थ काम मोक्ष सर्वचतुर्विध पुरुषार्थ सिद्धि पूर्वक यह जन्मनि परजन्मनि ज्ञान ज्ञान कृताकृत कायिक वाचिक मानसिक संसर्गिक चतुर्विधानं पापक्ष पूर्वक धन कुबेर वास दुष्ट ग्रह दोष तथा च पितृदोष वास्तुदोष डाकिनी साकिनी ग्रह पिशाच सर्वदोष विभवन पूर्वक काल सर्पादि दोष निवपन पूर्वक भगवती महामाया समलेश्वरी दिव्या कृपा लाभार्थम ज्वाला दिव्य कृपा लाभार्थम ह्रीं बगलां सर्वदुष्टानं वाचं मुखं परं समजीवाङ्गिल बुद्धि विनाशाय ह्रीं ओं स्वाहा बगलां कृपा लाभार्थम अद्य दिवसे रुद्राभिषेक नमक चमक पूजा कर्म कर्मणि अद्य भगवती सम्ब सदा शिवाय लिंगोपरिः ओम। कर्पूरमिश्रित सुगन्धि द्रव्योदकेन रुद्राभिषेक पूजा कर्मक्रमणे पार्श्वदेवतानां पूजन पूर्वकः आरती पुष्पाञ्जलि पर्यन्त ब्राह्मणद्वारां सङ्कल्पं करिष्ये। अस्मिन् सङ्कल्पिते कर्मणि सिद्धिरस्तु यावन्तर्वै देवान् कर्मे मनसि सङ्कल्पमस्तु। शिवं भवतु शिवं भवतु शिवं भवतु। बोले प्रेम से मंगलमूर्ति गणपति भगवान की जय।